जन्तुवो जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। पूर्वं लक्षणायाः प्रकारान्तरेण चत्वारः भेदाः सूचिताः। यथा सारूपा गौणी, सारूपा साध्यवसाना च, एवं शुद्धा गौणी, शुद्धा सारूपा लक्षणा, शुद्धा साध्यवसाना लक्षणा च। तत्र गौण्याः यौ द्वौ भेदौ स्तः, सारूपा साध्यवसाना च, तयोः उदाहरणद्वयं प्रस्तुतं। तत्र सारूपायाः उदाहरणं गौरवाहिकः इति, साध्यवसानायाः उदाहरणं गौरयम् इति। एवं उदाहरणद्वयं काव्यप्रकाशे प्रतिपादितम्। तत्र गौरवाहिकः गौरयम् इत्यादौ गोपदं लाक्षणिकं वर्तते। गोपदेन बोध्यः लक्ष्यार्थः कः इति विषये त्रीणि मतानि मम्मटेन प्रतिपादितानि। तत्र प्रथमं मतं वर्तते यत् गो शब्दस्य स्वार्थः मुख्यार्थः गोत्वं वर्तते। अत्र गोत्वेन सह गवीये वर्तमानाः गुणाः भवन्ति जाड्यमान्द्यादयः, ते एव लक्षणया बोध्यन्ते। अतः गोत्वसहचारिणः जाड्यमान्द्यादयः गुणाः गोपदनिष्ठया लक्षणया उपस्थाप्यन्ते, बोध्यन्ते। तदनन्तरं पुनः गो शब्दः लक्ष्यमाणान् जाड्यमान्द्यादीन् गुणान् प्रवृत्तिनिमित्तीकृत्य अभिधया बाहिकादिरूपम् अन्यं गुणिरूपम् अर्थं बोधयति इति प्रथमं मतं वर्तते। एतद् विषयेपि विचारः पूर्वं कृतः। एवं गोत्वसहचारी गुणः जाड्यमान्द्यादिः लक्ष्यार्थः अस्ति, लक्षणया उपस्थाप्यः वर्तते इति प्रथमं मतम्। इदं मतं काव्यप्रकाशे अनया पंक्त्या उपस्थापितम्। अत्र गौरवाहिकः इत्यादौ स्वार्थसहचारिणः स्वशब्देन गो शब्दः गृह्यते, तस्य अर्थः इत्यत्र अर्थशब्देन गोत्वं गृह्यते। तेन गोत्वेन स्वार्थेन सह ये चरन्ति गुणाः
जाड्यमान्द्यादयः ते एव जाड्यमान्द्यादयः गुणाः लक्ष्यमाणाः सन्ति, लक्षणया उपस्थाप्यमानाः एते गुणाः सन्ति। तो यद्यपि एते लक्ष्यमाणाः सन्ति तथापि एते गो शब्दस्य परार्थाभिधाने परस्य बाहिकादि रूपस्य अर्थस्य अभिधाने अभिधया प्रतिपादने प्रवृत्ति निमित्तत्वम् उपयान्ति, अर्थात प्रवृत्ति निमित्तानि भवन्ति इति केचित् इति प्रथमं मतं वर्तते। गो शब्दः गोत्वं प्रवृत्ति निमित्तीकृत्य गो व्यक्तिम् उपस्थापयति। गो शब्दः लक्ष्यमाणं गोत्व सहचारी गुणं प्रवृत्ति निमित्तीकृत्य अभिधया अन्यम अर्थम बाहिकादि रूपम अर्थम प्रतिपादयति इति केचित् इदं प्रथमं मतं वर्तते। द्वितीयं मतम् अस्ति गो शब्देन लक्षणया गुणाः एव अत्रापि बोध्यत्वेन स्वीक्रियन्ते। अत्रापि मते जाड्यमान्द्यादयः गुणाः लक्ष्याः सन्ति, लक्षणया उपस्थाप्यमानाः भवन्ति, किन्तु एते गुणाः गोत्वसहचारिणः न सन्ति, अपितु बाहिकत्वसहचारिणः सन्ति। गौरबाहिकः इत्यत्र बाहिकनिष्ठाः बाहिके विद्यमानाः ये जाड्यमान्द्यादयः गुणाः सन्ति ते एव गोपदेन लक्षणया उपस्थाप्यन्ते। अत्र गवि ये जाड्यमान्द्यादयः गुणाः सन्ति एवं बाहिके ये जाड्यमान्द्यादयः गुणाः सन्ति तेषाम् अभेदः वर्तते। गोगत जाड्यमान्द्यादि गुणः यः वर्तते तेनैव अभिन्नः गुणः बाहिकेऽपि वर्तते। एवं द्वितीयमते लक्ष्यार्थः वर्तते बाहिकगत जाड्यमान्द्यादि गुणः। गो शब्दस्य मुख्यार्थः वर्तते गोत्वम्। तर्हि गोत्वरूपस्य मुख्यार्थस्य बाहिकगतेन जाड्यमान्द्यादि रूपेण लक्ष्यार्थेन कः संबंधः इति जिज्ञासा भवति। तर्हि संबंधः स वर्तते स्वार्थ सहचारी गुणा भेदः। गोत्व सहचारिणः गविवर्तमानाः ये जाड्यमान्द्यादयः गुणाः सन्ति तैः गुणैः अभेदः अस्ति बाहिकगते जाड्यमान्द्यादि गुणे। अतः अत्र मुख्यार्थस्य गोत्वस्य लक्ष्यार्थस्य जाड्यमान्द्यादि गुणस्य च बाहिकगत जाड्यमान्द्यादि गुणस्य च स्वसहचारी
गुणाभेदः सम्बन्धः वर्तते। इत्थं बाहिकादयः ये परार्थाः सन्ति तद्गताः गुणाः एव अत्र लक्षणया बुध्यन्ते इति द्वितीयं मतम् अस्ति। द्वितीयमतस्य प्रतिपादने एतदपि उच्यते यत् प्रथममते यदुक्तं यत् गोशब्देन परार्थः अर्थात जाड्यमान्द्यादि गुणवान् यः वर्तते अर्थः सः अभिधया बोध्यते, किन्तु एतस्मिन् द्वितीये मते तदपि निराक्रियते खण्ड्यते यत् परार्थः यत्र न अभिधीयते अभिधया न बोध्यते। अतएव पंक्तिः अस्ति स्वार्थ सहचारी गुणाभेदेन। स्वशब्देन अत्र गोशब्दः ग्राह्यः, तस्य अर्थः यः वर्तते गोत्वं, तेन गोत्वेन सहचारिणः सह तिष्ठन्तः ये गुणाः सन्ति जाड्यमान्द्यादयः, तैः गुणैः अभेदेन परार्थगताः, परार्थं बाहिकादि रूपार्थं गताः बाहिकादि रूपार्थे वर्तमानाः गुणाः एव लक्ष्यन्ते, न तु गुणी लक्ष्यते या बोध्यते अथवा बोध्यते एव पदेन गुणिनः व्यावृत्तिः भवति कि गुणाः एव लक्ष्यन्ते लक्षणया उपस्थाप्यन्ते न परार्थः अभिधीयते अभिधया बोध्यते इति अन्ये। एवं द्वितीयं मतं वर्तते एतत्। एतद् द्वितीयं मतम् अभिधावृत्त मात्रिकादौ अपि प्रतिपादितम् अस्ति, किं बहुना त्रीणि अपि मतानि तत्र स्थितानि सन्ति। तत्र द्वितीय मत प्रतिपादने स्वार्थ सहचारी गुणसाजात्येन इति उक्तं वर्तते। मम्मटेन अत्र अभेद शब्दः प्रयुज्यते स्वार्थ सहचारी गुणाभेदेन इति। एतेन मम्मटः विवक्ष्यते यत् गविवर्तमानाः जाड्यमान्द्यादयः गुणाः एवं च बाहिकादौ विद्यमानाः जाड्यमान्द्यादयः गुणाः अभिन्नाः एव सन्ति, समानाः एके एव सन्ति। किन्तु मुकुलभट्टादिभिः साजात्यपदस्य प्रयोगः यः कृतः तेन प्रतीयते यत् गोगताः गुणाः भिन्नाः सन्ति, बाहिकगताः गुणाः भिन्नाः सन्ति, किन्तु तेषु साजात्यं वर्तते सादृश्यं वर्तते। अर्थात गवि विद्यमानः जाड्यगुणः भिन्नः वर्तते, बाहिके विद्यमानः जाड्यगुणः भिन्नः वर्तते, किन्तु द्वयोः जाड्यगुणयोः भिन्नयोः अपि सजातीयत्वम् अस्ति। जाड्यत्वनामिका जातिः
उभयत्र वर्तते। जाड्यत्वाभिधाना जातिः गोगते जाड्येऽपि वर्तते, एवं बाहिकगतेऽपि जाड्ये वर्तते। एवं मुकुलभट्टादीनां मते प्रतीयते यत् गोगतः जाड्यगुणः यः वर्तते तत् सजातीयः जाड्यगुणः बाहिके अस्ति, न तु स एव गुणः। किन्तु मम्मटः द्वयोः गुणयोः सजातीयत्वं न स्वीकरोति, अभेदम् एव स्वीकरोति। यतो हि तेन सिद्धान्तः कृतः यत् चतुष्टयी शब्दानां प्रवृत्तिः आश्रयभेदात् गुणक्रिया यदृच्छासु भेदः प्रतीयते। वस्तुतः गवीयः वर्तते जाड्यादि गुणः स एव बाहिकेऽपि वर्तते, किन्तु गोरूपः आश्रयः बाहिकरूपः आश्रयश्च भिन्नः अस्ति। तत्कारणात् अत्र भेदः प्रतीयते। भेदप्रतीतिः यत्र भ्रमात्मिका वर्तते इति पूर्वम् अभिधानिरूपणे प्रतिपादितम्। अन्यथा यदि भेदः स्वीक्रियेत तर्हि जातिरेव संकेतितः अर्थः इति पक्षः सिद्ध्येत। अतएव स्पष्ट प्रतिपत्तये मम्मटेन अभेद पदम् अत्र प्रयुक्तम्, न तु स्वार्थ सहचारी गुणसाजात्येन परार्थगता गुणा एव लक्ष्यन्ते इति प्रतिपादितम्। मुकुलभट्ट मतेन लक्ष्यार्थः बाहिकगतः जाड्यमान्द्यादि गुणः एव वर्तते, किन्तु स गुणः गोगत जाड्यमान्द्यादि गुणैः अभिन्नः नास्ति, अपितु तत्सजातीयः वर्तते। अतः स्वार्थ सहचारी गुण सजातीयत्वम् एव तन्मते मुख्यार्थ लक्ष्यार्थयोः संबंधः भवति। अर्थात स्वसहचारी गुण सजातीयत्वं संबंधः अस्ति मुख्यार्थ लक्ष्यार्थयोः मुकुलभट्ट मते। किन्तु मम्मटः स्पष्टं करोति अभेदः एव संबंधः वर्तते। तस्वार्थ सहचारी गुणाभेदेन परार्थगताः ये गुणाः सन्ति ते एव लक्षणया उपस्थाप्यन्ते। परार्थः जाड्यमान्द्यादि गुणवद रूपः गुणिरूपः बाहिकादिरूपः अर्थः गोपदेन न अभिधीयते, अभिधया न उपस्थाप्यते, यथा च प्रथमे मते उक्तम् इति अन्ये। एवं द्वितीयं मतम् अस्ति। मम्मटः सिद्धान्तं वदति यत् गोशब्देन जाड्यमान्द्यादि गुणवान् एव अत्र उपस्थाप्यते, गुणी एव उपस्थाप्यते, न तु गुणः। लक्ष्यार्थः अत्र गुणी एव वर्तते। तत्र मुख्यार्थ लक्ष्यार्थयोः संबंधः अस्ति साधारण गुणाश्रयत्वम्।
साधारणाः गुणाः सन्ति जाड्यमान्द्यादयः। ये गुणाः साधारण रूपेण सन्ति, ये बाहिकेऽपि जाड्यमान्द्यादयः तिष्ठन्ति, एवं ये जाड्यमान्द्यादयः गवी अपि तिष्ठन्ति। तो साधारणाः जाड्यमान्द्यादयः ये गुणाः सन्ति, तेषां गुणानाम् आश्रयत्वम् उभयत्र वर्तते। तो साधारण गुणाश्रयत्वेन अत्र गो शब्देन परार्थः गो सदृशः जाड्यमान्द्यादि गुणवान् बाहिकादि एव लक्ष्यः अस्ति, लक्ष्यते लक्षणया उपस्थाप्यते इति अपरे वदन्ति, अन्ये वदन्ति। टीकाकाराः वदन्ति यत् अपरे इत्यत्र न परे अपरे अर्थात अन्ये न वदन्ति, अर्थात स्वकीयाः ये विद्वांसः सन्ति ते वदन्ति, अर्थात इदं मतं समीचीनं वर्तते। अत्रैव मम मम्मटस्यापि सम्मतिः अस्ति। तो न परे अपरे स्वे वदन्ति। इदमेव मतं सम्यक्। लक्षणा क्रियते मुख्यार्थबाधां दूरीकर्तुं। लक्षणया तेन तादृशः अर्थ उपस्थापनीयः येन मुख्यार्थबाधः विनष्टः स्यात्, निराकृतः स्यात्। गुणे यदि लक्षणा क्रियते तर्हि गुणे लक्षणायां स्वीकृतायामपि मुख्यार्थबाधः पूर्ववदेव तिष्ठति। अतः लक्षणाकरणेऽपि कश्चन लाभः न जातः, किंचित् प्रयोजनं न सिद्धम्। द्रष्टुं शक्यते यत् प्रथममते गोगत जाड्यमान्द्यादि गुणः लक्ष्यः अस्ति। तर्हि गौर्बाहिकः इत्यत्र गोशब्दस्य अर्थः जातः गोगत जाड्यमान्द्यादि गुणः। तस्य अभेद संबंधः बाहिकेन पुनः बाधितः एव जातः। यथा गोपदार्थेन अभेदः प्रत्यक्षादि प्रमाणेन विरुद्धत्वात् बाधितः आसीत् कि गवा भिन्नः बाहिकः इति बोधः यथा बाधितः, तथैव गोगत जाड्यमान्द्या गुणा भिन्नः बाहिकः इत्यपि बोधः बाधितः एव भवति। अतः लक्षणा स्वीकारेपि किंचित् प्रयोजनं न सिद्धम्। द्वितीय मतेपि गोगत बाहिकगत जाड्यमान्द्यादि गुणः लक्ष्यः। तर्हि तत्रापि गुणानां बाहिकादि पदार्थेन सह अभेदः अन्वयः बाधितः एव भवति। गोनिष्ठ गुणाभिन्नः बाहिकः अथवा गोनिष्ठ गुणाभिन्न स्वगुणाभिन्नः बाहिकः इति द्वितीयमते बोधः भवति। सोऽपि बोधः बाधितः एव तिष्ठति। अतः गुणे लक्षणा न स्वीकरणीया अपितु गुणिनी लक्षणा स्वीकरणीया। ततश्च
जाड्यमान्द्यादि गुणवदभिन्नः बाहिकः इति निर्बाधः बोधः भवति। अतएव साधारण गुणाश्रयत्वेन परार्थ एव लक्ष्यते इति अपरे इति उक्तम्। इत्थं गौरबाहिकः इत्यादौ मुखं चन्द्रः इत्यादौ लक्षणा विषये त्रीणि मतानि सन्ति। वस्तुतः निष्कर्ष रूपेण मतद्वयं वक्तुं शक्यते। प्रथमं मतं भवति गुणे लक्षणा, द्वितीयं सिद्धान्तमतं भवति गुणिनी लक्षणा इति। तत्र प्रथममतस्यैव विभागद्वयं कर्तुं शक्यते। गोगत जाड्यमान्द्यादि गुणे लक्षणा अस्ति इति, अथवा बाहिकगत जाड्यमान्द्यादि गुणे लक्षणा वर्तते इति। एवं गुणलक्षणा पक्षः यः वर्तते स द्विधा भवति। एष द्विधोऽपि गुणलक्षणा पक्षः अत्र निराकृतः भवति, गुणिनी लक्षणा स्वीक्रियते। अत्र लक्षणायाः यः विभागः कृतः वर्तते शुद्धा गौणी चेति, तत्र प्रमाणं मम्मटेन उपस्थाप्यते। उक्तं च अन्यत्र। अन्यत्र शास्त्रे तत्र उक्तं वर्तते, तत्र प्रमाण रूपेण यत्र वदति अभिधेया विना भूत प्रतीतिर्लक्षणोच्यते लक्ष्यमान गुणैर्योगात् वृत्तेरिष्टातु गौणता। अत्र अभिधेया विना भूत प्रतीतिः लक्षणा उच्यते इत्यनेन अत्र लक्षणायाः लक्षणं प्रतिपादितम्। मीमांसक मते हि लक्षणा अन्या वृत्तिः अस्ति एवं गौणी वृत्तिः अन्या वर्तते। तेषां मते शक्तिः लक्षणा गौणी चेति तिस्रः वृत्तयः सन्ति। तत्र लक्षणा का अस्ति तर्हि उच्यते अभिधेया विना भूत प्रतीतिः। यभिधेयः मुख्यार्थः उच्यते। अभिधातुं योग्यः यभिधया उपस्थापनीयः मुख्यार्थः, तेन यभिधेयेन अविनाभूतः। अविनाभूतः इति पदस्य अर्थः वर्तते संबद्धः। तो मुख्यार्थेन यभिधेयेन संबद्धः यः अर्थः वर्तते तस्य अर्थस्य प्रतीतिः लक्षणा अस्ति। अत्र प्रतीति शब्दे तिन प्रत्ययः वर्तते। स तिन प्रत्ययः करणे अस्ति इति बालबोधिन्यादौ उक्तं वर्तते। प्रतीयते बोध्यते उपस्थाप्यते अनया इति प्रतीतिः।
तेन मुख्यार्थ संबद्धार्थ बोध जनकः व्यापारः लक्षणाय अस्ति। अर्थात येन व्यापारेण मुख्यार्थेन संबद्धस्य अर्थस्य उपस्थितिः भवति, स व्यापारः लक्षणा। मुख्यार्थ संबद्धार्थोपस्थिति करणभूतः व्यापारः लक्षणा इति सिद्ध्यति। किंतु विवरणकारादिभिः प्रतीति शब्दे अत्र करणे क्तिन् प्रत्ययः न स्वीकृतः, अपितु भावे अर्थात उपस्थिति ही एव लक्षणा। प्रतीति शब्दस्य अर्थ उपस्थिति ही वर्तते। मुख्यार्थ संबद्धार्थस्य उपस्थिति ही एव लक्षणा अस्ति। उपस्थिति ही अत्र स्मृति ही, तो स्मरणात्मकं यत् ज्ञानं वर्तते तज्ज्ञानमेव लक्षणा अस्ति। एतत् एव अत्र व्यापारः वर्तते। तज्जन्यजनकत्वे सति तज्जन्यत्वम् उपस्थितो यत्र वर्तते। अत्र ही तटादेः उपस्थितिः अत्र मुख्यार्थजन्या वर्तते, परंपरया गोपदजन्या वर्तते, और गोपदेन जायमानः यः भवति गंगातटे घोषः इति शाब्दबोधः, तस्य जनिकायपि तटोपस्थितिः भवति। अतः उपस्थितिः एव लक्षणा इति विवरणकारादीनां मतम्। यदस्तु अस्माभिस्तु एतद् ज्ञातव्यं यत् मुख्यार्थेन संबद्धस्य अर्थस्य ज्ञानं येन उपस्थितिः वा येन व्यापारेण भवति सा लक्षणा। तत्र गौण्यां लक्षणायामपि मुख्यार्थेन संबद्धस्यैव अर्थस्य उपस्थितिः भवति, किन्तु तत्र विशेषः वर्तते। तत्र मूलं वर्तते जाड्यमान्द्यादि रूपः साधारणः गुणः तत्र कारणं भवति। अतः या वृत्तिः वर्तते तस्याः वृत्तेः गौणता स्वीक्रियते। अत्र या शब्दवृत्तिः अस्ति सा साधारणान् गुणान् अवलम्ब्य गुणिरूपम् अर्थम् उपस्थापयति। अतः वृत्तेः गुणयोगात् अत्र वृत्तिः गौणी उच्यते। गौणता तत्र भवति, अर्थात गौण शब्दवाच्यता तत्र वृत्तौ भवति। तो लक्ष्यमाण गुणैः योगात् अत्र लक्ष्यमाणाः अत्र द्वितीय पक्षे अत्र तृतीय पक्षे यः पक्षः सिद्धान्तभूतः वर्तते तत्र लक्ष्यार्थः
गुणः न भवति गुणी भवति, किंतु तत्रापि वृत्तिः या वर्तते तस्याः अन्यार्थे प्रवृत्तेः कारणं वर्तते लक्ष्यमानः अर्थात बोध्यमानः साधारणः जाड्यमान्द्यादि रूपः गुणः। प्रत्यक्षादि प्रमाणेन तत्र बाहिकादौ जाड्यमान्द्यादि गुणः गृहीतः भवति, स एव जाड्यमान्द्यादि गुणः गृहीतः भवति, यह गुणः गविगृहीतः अस्ति। अतः लक्ष्यमाण इति अत्र लक्षणया बोध्यमान इति तु अर्थः न कर्तव्यः। तृतीय पक्षे यतो हि लक्षणया बोध्यमानाः तृतीय पक्षे गुणाः न भवन्ति, अपितु गुणी एव तत्र भवति। अतः प्रत्यक्षादि प्रमाणेन लक्ष्यमाणाः बाहिके गवादौ च बोध्यमानाः गृह्यमानाः ये भवन्ति जाड्यादयः गुणाः, तान् एव गुणान् निमित्तीकृत्य वृत्तिः यत्र शब्दव्यापारः प्रवर्तते। अतः बोध्यमान गुणयोगात् ऐसा वृत्तिः गुणनिमित्तिका साधारण गुणनिमित्तिका ऐसा वृत्तिः गौणी उच्यते। वृत्तेः गौणता अत्र वर्तते। किंतु द्वितीय तृतीय मतयोः लक्षणायाः विषयाः गुणाः एव भवन्ति। तो शब्दवृत्तिः या भवति तस्याः विषयाः उपस्थाप्याः जाड्यमान्द्यादयः गुणाः भवन्ति। ते जाड्यमान्द्यादयः गुणाः गोगताः भवन्तु अथवा बाहिकगताः गुणाः भवन्तु। तो ऐसा वृत्तिः जाड्यमान्द्यादि गुणान् विषयीकरोति। अतः लक्ष्यमाणानां लक्षणया बोध्यमानानां गुणानां योगात् ऐसा अस्याः वृत्तेः गौणता गौणपदवाच्यता स्वीकृता भवति इति अर्थः अत्र वर्तते। किंतु सिद्धांत पक्षे तु बोध्यमानाः ये गुणाः सन्ति तन्निमित्तकत्वात् अत्र अमुख्या शब्दवृत्तिः प्रवर्तते। अतः अमुख्यायाः शब्दवृत्तेः गुणेभ्यः आगतत्वात् गौणी इति नाम कृतं वर्तते। तत आगतः इति सूत्रेण गुणेभ्यः आगता गुणान् निमित्तीकृत्य आगता वृत्तिः गौणी इति। एवं गुणयोगात् या वृत्तिः सा गौणी, किंतु या वृत्तिः अमुख्यः व्यापारः गुणान् निमित्ती न करोति। मुख्यार्थ संबंधादेव या वृत्तिः प्रवर्तते सा वृत्तिः लक्षणा तैः उक्ता। काव्य प्रकाशकारस्तु
द्वयोः लक्षणाभेदत्वम्। अत्र अभिधेया विनाभूत प्रतीतिर्लक्षणोच्यते इत्यत्र अविनाभूत शब्दः प्रयुक्तः। अविनाभूत शब्दस्य यथा श्रुतार्थः भवति नित्यसम्बद्धः। यः पदार्थः येन विना न भवति स पदार्थः अविनाभूतः उच्यते। यथा धूमः वह्निं विना न भवति, अतः वह्निना अविनाभूतः वर्तते धूमः। धूमः नान्तरीयकः अस्ति। नान्तरीयकः अंतरेण विना यः न भवति स नान्तरीयः। नान्तरीयः एव नान्तरीयकः। गहादिभ्यः छः इति नान्तरीयकः भवति। अत्र न शब्दस्य न तु नय न इति अव्ययरूपः यः नय भिन्नः शब्दः तस्य समासः यत्र कृतः वर्तते। अन्यथा तु नयः समासः यदि स्यात् तर्हि तु अत्र अनन्तरीयकः इति शब्दः स्यात्। धूमः नान्तरीयकः इति वक्तुं शक्यते, यतो हि धूमः वह्निम् अंतरेण न भवति। वह्निं विना न भवति, अतः अविनाभूतः। तो नित्य संबद्ध इत्यर्थः भवति अविनाभूत शब्दस्य। तर्हि किम् अविनाभूत शब्दस्य अर्थः यत्र नित्य संबद्ध इति स्वीकरणीयम् अथवा अत्र संबद्ध मात्रम् इत्यर्थः स्वीकरणीयः इति प्रश्नः भवति। अविनाभावः नित्य संबंधः भवति। तर्हि अविनाभूत इत्यनेन सूचितं यत् मुख्यार्थेन सह यस्य अर्थस्य अविनाभावः भवेत्, तर्हि अविनाभावः अत्र नित्य संबंधः ग्राह्यः अथवा व्यभिचरित संबंधोपि अत्र ग्राह्यः इति शंका जायते। तत्र अग्रे ग्रंथे लिख्यते अविधेया विनाभूत इत्यत्र अविनाभूत शब्देन मुख्यार्थस्य लक्ष्यार्थेन यः अविनाभावः सूचितः अथवा लक्ष्यार्थस्य मुख्यार्थेन यः अविनाभावः सूचितः सो विनाभावः अत्र संबंधमात्रं वर्तते। मात्र शब्दः यत्र कार्त्स्ने वर्त्यते संपूर्ण रूपे अर्थे, तदेव उच्यते अविनाभावोऽत्र संबंधमात्रम् न तु नान्तरीयकत्वम्। अविनाभाव शब्देन यत्र सर्वे संबंधा ग्रहीतुं शक्यन्ते। स संबंधः नित्यः भवेत्, व्याप्तिरूपः नित्यः भवेत् अथवा व्यभिचरितः संबंधः भवेत्। नान्तरीयकत्वं नास्ति, अर्थात व्याप्ति रूपः संबंधः नित्यः संबंधः यत्र न स्वीकर्तुं शक्यते।
अतः यभिधेया विना भूत प्रतीतिर्लक्षणोच्यते इत्यस्य अर्थः भवति कि यभिधेयेन मुख्यार्थेन येन केनापि अव्यभिचारिणा व्यभिचरितेन वा संबंधेन संबद्धः यः अर्थः तस्य प्रतीतेः करणभूतः व्यापारः लक्षणा उच्यते। स अविनाभावोऽत्र संबंधमात्रं न तु नान्तरीयकत्वम् इति प्रतिपादितम्। यदि अविनाभावः एव गृह्यते तर्हि कः दोषः? तर्हि लक्षणायाः अव्याप्तिः भवति। कुत्र? मंचाः क्रोशन्ति, अत्र लक्षणा वर्तते। मंचपदेन बोध्यः मुख्यार्थः यः वर्तते मंचरूपः, स क्रोशन क्रियायाः कर्ता भवितुं नार्हति। मंचपदवाच्यस्य अर्थस्य जडत्वेन क्रोशन क्रियाकर्तृत्वं तत्र न संभवति। अतः मुख्यार्थबाधः जातः। तर्हि मंचपदस्य लक्षणा मंचस्थ पुरुषे क्रियते। अत्र मंच शब्दस्य यः मुख्यार्थः यश्च लक्ष्यार्थः पुरुषः तयोः आधाराधेय भावः संबंधः अर्थात अथवा संयोग संबंधः तयोः वर्तते कि मंचस्थाः पुरुषाः क्रोशन्ति इत्यर्थः। अत्र लक्ष्यार्थस्य पुरुषरूपस्य मुख्यार्थेन मंचरूपेण नित्यः संबंधः नास्ति। संयोगः वर्तते। कदाचित् मंचेषु पुरुषाः तिष्ठन्ति, आक्रोशनं कुर्वन्ति, कदाचित् च न तिष्ठन्ति। अत्र अभिधेयस्य मंच पदार्थस्य लक्ष्यार्थेन सह अविनाभावः न वर्तते। तो यदि अविनाभावः भावपदस्य नान्तरीयकत्वं नित्यसंबन्धः इति अर्थः गृह्यते तर्हि मंचानां पुरुषैः सह नित्यसंबन्धाभावात् अत्र लक्षणाया प्रवृत्तिः न स्यात्। किन्तु अत्रापि लक्षणा स्वीक्रियते। अत्रापि मंच संबद्धाः पुरुषाः क्रोशन्ति इति लक्षणया लक्षणा प्रयुज्यः बोधः भवति। अतः अग्रे ग्रंथे लिख्यते तत्वे हि। तत्वे इति पदस्य अर्थः वर्तते नान्तरीयकत्वे। अविनाभाव शब्दस्य अर्थः यदि नान्तरीयकत्वं क्रियते, नित्यसंबंधः क्रियते, अविनाभूत शब्दस्य अर्थः नित्यसंबद्धरूपः अर्थः क्रियते, तदा नान्तरीयकत्वे रूपे अर्थे तत्वे गृहीते सति मंचाः क्रोशन्ति इत्यादौ न लक्षणा स्यात्। एवं अविनाभूत पदेन सर्वे संबंधाः ग्राह्याः, न तु व्याप्तिरूपः नित्यः एव संबंधः अत्र ग्रहीतुं शक्यते। लक्षणायाः अव्याप्तेः, अत्र अव्याप्तेः इति। किंच अपरः दोषः अपि अत्र आगच्छति। यदि
अविनाभूत शब्दस्य नित्य संबंध रूपः अर्थः क्रियते तर्हि तु अर्थापत्या एव अन्यार्थस्य बोधः स्यात्। यत्र नित्य संबंधः तत्र अर्थापत्ति प्रमाणं भवति प्रवर्तते मीमांसक मते, न्याय मते तु अनुमान प्रमाणं प्रवर्तते। यथा धूमज्ञानेन वह्नेः ज्ञानं यदस्ति कि पर्वतो वह्निमान् धूमात् इति धूमपदं यत् श्रूयते तेन वह्नेः ज्ञानम् अनुमान प्रमाणजन्यं स्वीक्रियते। शब्द प्रमाणस्य तत्र कल्पना न क्रियते। पीनो देवदत्तो दिवा न भुङ्क्ते इत्यत्र पीनत्वस्य भोजनेन नित्यः संबंधः वर्तते। अतः पीनत्वज्ञानात् तत्र भोजनस्य कल्पना भवति। दिनाधिकरणक भोजनाभाव विशिष्टे देवदत्ते पीनत्वस्य दर्शनेन अथवा पीनत्वस्य शब्दतः ज्ञानेन रात्रि भोजन रूपः अर्थः यः ज्ञायते सोऽर्थः अर्थापत्तेः श्रुतार्थापत्तेः वा विषयः भवति। अतः तत्र शब्द प्रमाणस्य अवसरः नास्ति। शब्द प्रमाणं यत्र प्रवर्तते तत्रैव शब्दे लक्षणा स्वीक्रियते। लक्षणा तु शब्दवृत्तिः अस्ति। अतः तत्र शब्दस्य उपयोगः न भवति। शब्दस्य उपयोगः तत्र भवति यत्र कश्चन अर्थः प्रमाणान्तरेण अज्ञातः अर्थः बोध्यते। यतो हि मीमांसक मते अनधिगतार्थगन्त्री प्रमाणम् प्रमाणान्तरेण अनधिगतस्य अर्थस्य ज्ञातस्य अर्थस्य बोधः शब्देन क्रियते। अनन्यलभ्यो हि शब्दार्थः अन्येन प्रमाणेन यः अर्थः अलभ्यः अज्ञातः तत्रैव शब्द प्रमाणस्य प्रवृत्तिः भवति। तो यदि आक्षेपेनैव अर्थस्य अत्र बोधः स्यात्, मुख्य संबद्धस्य अर्थस्य बोधः स्यात्, तर्हि शब्द प्रमाणस्य तत्र प्रवृत्तिः एव न भवेत्। एवं च लक्षणायाः कुत्र उपयोगः यत्र भवेत्, यतो हि लक्षणा तु शब्दवृत्तिः। तदेव अग्रे उच्यते अविनाभावे च आक्षेपेनैव सिद्धेः लक्षणायाः न उपयोगः इति उक्तम् इति पूर्वमेव उक्तं वर्तते मम्मटेन। पूर्वं यदा मुकुलभट्टस्य मतम् आसीत् यत् पीनो देवदत्तो दिवा न भुङ्क्ते इत्यत्र रात्रिभोजनं लक्ष्यम् शब्दस्य लक्षणाव्यापारेण बोध्यं वर्तते। तस्य खण्डनं पूर्वं यत् कृतं तत्रैव उक्तम्। अतः यविधेया विनाभूत इत्यत्र यविनाभूत शब्देन संबद्धमात्रम् इत्यर्थः, अविनाभाव शब्देन संबंधमात्रम् इत्यर्थः स्वीकरणीयः भवति। तर्हि अर्थः जातः यत् मुख्यार्थेन यः कश्चन अर्थः येन केनापि संबंधेन संबद्धः भवति तस्यैव अर्थस्य उपस्थितिः लक्षणया भवति।
एवं अभिधेया विना भूत इत्यत्र यविना भूत पदस्य कः विवक्षितः अत्र अर्थः इति अत्र ग्रन्थे प्रतिपादितम्। एवं गौणी सारूपाया लक्षणा तस्याः उदाहरणं दत्तं गौर्वाहिकः। साध्यवसानायाः गौण्याः साध्यवसानायाः उदाहरणं दत्तं गौरयम्। पुनः अग्रे शुद्धा या सारूपा वर्तते, शुद्धा या वर्तते साध्यवसाना तस्याः लक्षणं दत्तं वर्तते। आयुर्घृतम् आयुरेवेदम् इत्यादौ च सादृश्यादन्यत् कार्यकारणभावादि सम्बन्धान्तरम्। तत्र घृतं वर्तते प्रस्तुतं वक्तुः प्रत्यक्षं घृतम् अस्ति। घृतम् एव उद्दिश्य स वदति इदम् आयुः अस्ति। तो घृते यत्र आयुष्त्वम् आरोपितं वर्तते। घृतं वर्तते विषयः आरोपाश्रयः, आरोप्यमानं च अत्र वर्तते आयुः। अत्र मुख्यार्थः बाधितः, यतो हि नामार्थयोः अभेदः सम्बन्धः भवति। अतः आयुरभिन्नं घृतम् इति यः बोधः स प्रत्यक्ष प्रमाणेन बाधितः, यतो हि आयुपदार्थः भिन्नः घृतपदार्थश्च भिन्नः वर्तते। तयोः अभेदः तादात्म्यं न भवितुम् अर्हति। अतः आयुः इति पदे लक्षणा प्रवर्तते, मुख्यार्थबाधः वर्तते। तर्हि अत्र आयुः पदेन लक्षणया कारणरूपः अर्थः लक्ष्यार्थः वर्तते। तर्हि आयुष्कारणा भिन्नं घृतम् इति लाक्षणिकः बोधः भवति। अत्र मुख्यार्थस्य आयुषः लक्ष्यार्थस्य च घृतादेः कार्यकारणभावः सम्बन्धः वर्तते। घृतसेवनेन हि आयुः वर्धते। अतः अत्र कार्यकारणभावः सम्बन्धः वर्तते। स कार्यकारणभावसम्बन्धः सादृश्यं नास्ति, सादृश्यात् भिन्नं वर्तते। अतः शुद्धा सारूपा लक्षणा अत्र अस्ति। आयुः पदे शुद्धा सारूपा लक्षणा। आयुः एव इदम्। अत्र इदम् इत्यनेन इदम् इति विशेषणम् आयुषः एव वर्तते। आयुः एव प्रत्यक्षीकृत्य पुरस्कृत्य वक्ता वदति कि प्रत्यक्षीभूतम् आयुः अस्ति। इदम् इति घृतस्य बोधकं नास्ति। तथा सति इदं पदेन घृतस्य विषयस्य उपस्थितिः स्यात्, तर्हि अत्रापि सारूपात्वम् एव स्यात्, साध्यवसानात्वं न भवेत्। अतः प्रत्यक्षीभूतम् आयुः। अत्र आयुः इति पदेनैव अत्र
घृतस्यापि विषयस्य उपस्थितिः आयुष्कारणत्वेन घृतस्यापि उपस्थितिः विषयस्य भवति। अतः विषयस्य घृतस्य अत्र अनुपादानं वर्तते। निगीर्णं वर्तते यत्र घृतं, यः विषयः वर्तते स निगीर्णः, घृतरूपः विषयः निगीर्णः अत्र। अतः सारूपा साध्यवसानलक्षणा। तदेव उच्यते आयुर्घृतम् आयुरेवेदम् इत्यादौ च सादृश्यात् अन्यत् कार्यकारणभावादि सम्बन्धान्तरं भवति। एवं अन्यदपि गंगायां घोषाः कुन्ताः प्रविशन्ति इत्यादौ मुख्यार्थलक्ष्यार्थयोः सम्बन्धः सादृश्यात् भिन्नः भवति। अतः शुद्धा एव लक्षणा तत्र भवति। अत्र तु शुद्धा सारूपा शुद्धा साध्यवसानाय। एवमादौ च कार्यकारणभावादि लक्षण पूर्वे आरोपाध्यवसाने। तो आरोपः वर्तते आयुर्घृतम् इत्यादौ, यत्र कार्यकारणभावादि रूपः हेतुः पूर्वं वर्तते। तो कार्यकारणभावादि रूपमेव संबंधं निमित्तीकृत्य अत्र लक्षणा वर्तते। अतः शुद्धा सारूपा शुद्धा साध्यवसाना च लक्षणा यह अस्ति। एवं सारूपात्वेन साध्यवसानात्वेन च लक्षणायाः चत्वारः भेदाः अत्र प्रतिपादिताः।